इदमासं सलिलमेवास प्रजापतेकः पुष्करपर्णे समभवत् तस्यान्तर्मनसि कामः समवर्तते इदं विधिः। ओम श्रीवरगुरुवीरभद्रेश्वरस्वामिदेवताभ्यां नमः। नारिकेळरसेन स्नापयामि। ओम आपो वा इदमागं सलिलमेवास प्रजापतिरेकः पुष्करपर्णे समभवतु तस्यान्तर्मनसि कामः समवर्तते इदं विधिः। ओम आपो वा इदमासं सलिलमेवास प्रजापतिरेकः पुष्करपर्णे समभवतु तस्यान्तर्मनसि कामः समवर्तते इदं विधिः। ओम श्रीवरगुरुवीरभद्रेश्वरस्वामिदेवताभ्यां नमः। नारिकेळरसेन स्नापयामि मूलमन्त्रेण शुद्धोदकेन स्नापयामि। ओम आपो ओम गन्धद्वारानुराधश्च विष्णुस्तां कृष्णीं ईश्वरीयं सर्वभूतानां तामिवोपयेष्यम्। ओम श्रीवरगुरुवीरभद्रेश्वरस्वामिदेवताभ्यां नमः। चन्दनोदकेन स्नापयामि मूलमन्त्रेण शुद्धोदकेन स्नापयामि। कः पुष्करभरणे समभवत् तस्यान्तर्मनसि कामः समवर्तते इदं। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं वन्दनां मृत्योर्मुक्षीयमामृताः। ओम श्रीवरगुरुवीरभद्रेश्वरस्वामिदेवताभ्यां नमः। भस्मोदकेन स्नापयामि मूलमन्त्रेण शुद्धोदकेन स्नापयामि। ओम श्रीवरगुरु ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं रुरार्कण्यो वन्दनां मृत्योर्मुक्षीयमामृताः। त्वं शेष्यं कुङ्कुमोदकेन स्नापयामि मूलमन्त्रेण शुद्धोदकेन स्नापयामि। ओम गन्धद्वारं श्री वरगुरुवीरभद्रेश्वरस्वामिदेवताभ्यां नमः। कुङ्कुमोदकेन स्नापयामि मूलमन्त्रेण शुद्धोदकेन स्नापयामि। एवं हृदयान्यास ब्रह्मपूर्वस्वामिनि दिग्बन्धः ध्यानम्। ओम आपातालनभस्तलान्तर्मोर ब्रह्माणमा विश्वज्योतिस्फाटिकलिङ्गमौळि विलसत्पूर्णेतु वान्तामृतैस्तोकामृतमेकवारमुनिशोदण्डहस्ताः वृक्षारुद्राक्षघोषासुललितभवाशाम्बवामूर्तिवेदाः श्रीरुद्रसूक्तसकटितोपमानप्रयत्यन्तसौख्यं शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकं शुद्धं मनजिदानन्दं शिवतमा शिवं बभोवते धनुः शिवाचलव्यः यातमतयानो ब्रह्मणयाते रुद्रशिवातनोरघोरा कामराजिनीदयानस्तनुवाषण्णमयाकेशं कावितादशीर्यां गिरिशन्दास्तेः विवर्षस्तवे शिवां गिरिदतां कुरुमाहिगंसि पुरुषं जगत्मो विराहिता उदयनं गोप अदृशन्नुदः हरिः उदयनं विश्वाभूतानि सद्दृष्ट हृदयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय वीरुषे अतो ये सत्त्वान्तेभ्यो करं नमः। प्रपञ्चतन्मनस्तमयोरात्योर्जां जासते हस्तैषवः पराता भगवो उप अवदत्यधनस्वगं सहस्राक्षिषते निशीर्यशल्यानामुख शिवो न सुमना भविद्युम्नः कपर्दिनां शल्यो बाणवागमुता अनेशन्नश्रेषवापुरश्रीशङ्गतिः स्मान् विश्वतस्त्वमयक्ष्मया परिदते नमो बाहुभ्यां दवधन्वने परिदे धन्वनाय शिवाय श्रीमन्महादेवाय आचम्यं समर्पयामि। सप्तसप्तातः समुद्र गिरयश्च सर्वे स्मासन् दन्तसिन्धवः सर्वरूपातश्च विश्वाभूषणयोरसाश्च येनैष भूतस्तिष्ठत्यन्तरात्मा। ओम